मी श्रीसूक्त सुरू करत आहे. हिरण्यवर्णामिति पंचदशर्षस्य सूक्तस्य आनन्दकर्दमचिक्लितेन्दिरासुतारुषयः श्रीरग्नित्येत्युमे देवते आद्यात्रिष्टौ ततो अष्टानुष्टुभ चतुर्थी प्रस्तारपङ्क्ति पंचमी षष्ट्यौ त्रिष्टुभौ ततो अष्टानुष्टुभ प्रस्तारपङ्क्ति जपे विनियोगः वर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वपुरुषाणाम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपौवये श्रीरमादेवीर्जुषदां कां सोऽस्मितां हिरण्यप्राकारामारधरां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहौपौवये श्रियं चन्द्रां प्रभातां यशसा ज्वलन्तीं श्रियं लोके देवज्योष्टामुदारां तां पद्मिनीं मिहिं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यन्त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽत बिल्वः तस्य फलानुतपसानुदन्तीं मायान्तरायाश्च बाह्या अलक्ष्मीम् उपैतु मां देवसखः कीर्तिश्यमणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिं समृद्धिं ददातु मे क्षुप्तिपाशां मलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं च सर्वान् निर्णद मे गृहात् गन्धद्वारान् दुरादर्शां नित्यपुष्टां किरीशणीम् ईश्वरीं सर्वभूतानां तामिहौपौवये श्रियं मनसः काममाकूतिं वाचः सत्यमहिमहीं पशूनां रूपमन्यस्यं मयि श्रीश्रयसां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं सृजन्तु स्निग्धानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह यःकरणीं यष्टीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह तामावह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वपुरुषाणां शुचिप्रयतो भूत्वा भूयादाज्यमन्वहं पंचदशर्षस्य सततं जपेत् आनने पद्म उरुपद्माक्षि पद्मसम्भवे तनमे भजसि पद्माक्षि येन सौख्यल्लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे जुषतां देवीन् सर्वान् कामांश्च देहि मे
पद्मपत्रे पद्मप्रिय पद्मफलायताक्षी विश्वप्रिय विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व पुत्रं पौत्रं धनं धान्यम् अस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो नमस्तु ते वैनतेयं पिब सोमं पिब प्रिवृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिना न क्रोधो न च मात्सर्यं न लोभो नाशुभामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् निलये सरोजहस्ते धवलतराङ्कुशगन्धमाल्यशोभे भगवती हरिवल्लभे त्रिभुवनभूतिकरि प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं लक्ष्मीं सखीं देवीं नमाम्याच्युतवल्लभान् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् अन्धकर्दमश्रीदक्षिक्लित इति विश्रुतः ऋषयश्च श्रियपुत्रा श्रीर्देवतामता ऋणरोगादिदारिद्र्य पापक्षुद अपमृत्युवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा श्रीर्वरचस्य मायोश्य मारोग्यमाविदात् रोहमानं मह्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः।